श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। हिरण्यनाभो मैनाको निशम्य लवणाम्भसः हिरण्यनाभो मैनाको निशम्य लवणाम्भसः उत्पपात जलातूर्णम् महाद्रुमलतायुतः उत्पपात जलातूर्णम् महाद्रुमलतायुतः हिरण्यनाभो मैनाको निशम्य लवणाम्बसः उत्पपात जलातूर्णम् महाद्रुमलतायुतः ससागरजलं भित्त्वा बभूवाभ्युत्युतस्तदा ससागरजलं भित्त्वा बभूवाभ्युत्थितस्तदा यथा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः यथा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः ससागरजलं भित्त्वा बभूवाभ्युत्थितस्तदा यथा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः स महात्मा मुहूर्तेन पर्वतः सलिलावृतः स महात्मा मुहूर्तेन पर्वतः सलिलावृतः दर्शयामास शृङ्गाणि सागरेण नियोजितः दर्शयामास शृङ्गाणि सागरेण नियोजितः स महात्मा मुहूर्तेन पर्वतः सलिलावृतः दर्शयामास शृङ्गाणि सागरेण नियोजितः शातकुम्भमयै शृङ्गैः सकिन्नरमहोरगैः शातकुम्भमयै शृङ्गैः सकिन्नरमहोरगैः आदित्योदय संकाशैः आलिखद्भिरिवाम्बरम् आदित्योदय संकाशैः आलिखद्भिरिवाम्बरम् शातकुम्भमयै शृङ्गैः सकिन्नरमहोरगैः आदित्योदय संकाशैः आलिखद्भिरिवाम्बरम् तप्तजाम्बूनदै शृङ्गैः पर्वतस्य समुत्थितैः तप्तजाम्बूनदै शृङ्गैः पर्वतस्य समुत्थितैः आकाशं शस्त्रसङ्काशम् अभवत् काञ्चनप्रभम् आकाशं शस्त्रसङ्काशम् अभवत् काञ्चनप्रभम् तप्तजाम्बूनदै शृङ्गैः
पर्वतस्य समुत्थितैः आकाशं शस्त्रसङ्काशम् अभवत् काञ्चनप्रभम् जातरूपमयै शृङ्गैः जातरूपमयै शृङ्गैः भ्राजमानैः स्वयं प्रभैः राजमाने स्वयं प्रभैः जातरूपमयै शृङ्गैः जातरूपमयै शृङ्गैः भ्राजमानैः स्वयं प्रभैः राजमाने स्वयं प्रभैः आदित्यशतसङ्काशः आदित्यशतसङ्काशः सोऽभवद्गिरिसत्तमः सोऽभवद्गिरिसत्तमः आदित्यशतसङ्काशः आदित्यशतसङ्काशः सोऽभवद्गिरिसत्तमः सोऽभवद्गिरिसत्तमः जातरूपमयै शृङ्गैः राजमानै स्वयं प्रभैः आदित्यशतसङ्काशः सोऽभवद्गिरिसत्तमः तमुत्थितमसङ्गेन तमुत्थितमसङ्गेन हनुमानग्रतस्थितम् हनुमानग्रतस्थितम् तमुत्थितमसङ्गेन तमुत्थितमसङ्गेन हनुमानग्रतस्थितम् हनुमानग्रतस्थितम् मध्ये लवणतो यस्य मध्ये लवणतो यस्य विघ्नोऽयमिति निश्चितः विघ्नोऽयमिति निश्चितः मध्ये लवणतो यस्य मध्ये लवणतो यस्य विघ्नोऽयमिति निश्चितः विघ्नोऽयमिति निश्चितः तमुत्थितमसङ्गेन हनुमानग्रतस्थितम् मध्ये लवणतो यस्य विघ्नोऽयमिति निश्चितः स तमुच्छितम् अत्यर्थम् समुचितमध्यर्थम् महावेगो महाकपिः महावेगो महाकपिः स तमुच्छितम् अत्यर्थम् समुचितमध्यर्थम् महावेगो महाकपिः महावेगो महाकपिः स तमुच्छ्रितम् अत्यर्थम् समुचितमध्यर्थम् महावेगो महाकपिः महावेगो महाकपिः पुरसा पातयामास पुरसा पातयामास जीमूतमिव मारुतः जीमूतमिव मारुतः पुरसा पातयामास पुरसा पातयामास जीमूतमिव मारुतः जीमूतमिव मारुतः स तमुच्छ्रितम् अत्यर्थम् महावेगो महाकपिः पुरसा पातयामास जीमूतमिव मारुतः स तथा पातितस्तेन स तदा पातितस्तेन कपिना पर्वतोत्तमः कपिला पर्वतोत्तमः स तथा पातितस्तेन स तदा पातितस्तेन कपिना पर्वतोत्तमः कपिला पर्वतोत्तमः बुद्ध्वा तस्य कपेर्वेगम् बुद्ध्वा तस्य कपेर्वेगम् जहर्ष च ननाद च जगर्ष च ननाद च बुद्ध्वा तस्य कपेर्वेगम् बुद्ध्वा तस्य कपेर्वेगम् जहर्ष च ननाद च जगर्ष च ननाद च स तथा पातितस्तेन कपिला पर्वतोत्तमः बुद्ध्वा तस्य कपेर्वेगम् जहर्ष च ननाद च तमाकाशगतं वीरम् तमाकाशगतं वीरम् आकाशे समुपस्थितः आकाशे समुपस्थितः तमाकाशगतं वीरम् तमाकाशगतं वीरम् आकाशे समुपस्थितः आकाशे समुपस्थितः प्रीतो हृष्टमना वाक्यम् प्रीतो हृष्टमना वाक्यम् अब्रवीत् पर्वतः कपिम् अब्रवीत् पर्वतः कपिम् प्रीतो हृष्टमना वाक्यम् प्रीतो हृष्टमना वाक्यम् अब्रवीत् पर्वतः कपिम् अब्रवीत् पर्वतः कपिम् तमाकाशगतं वीरम् आकाशे समुपस्थितः प्रीतो हृष्टमना वाक्यम्
अब्रवीत् पर्वतः कपिम् मानुषं धारयन् रूपम् मानुषं धारयन् रूपम् आत्मनः शिखरे स्थितः आत्मनः शिखरे स्थितः मानुषं धारयन् रूपम् मानुषं धारयन् रूपम् आत्मनः शिखरे स्थितः आत्मनः शिखरे स्थितः दुष्करं कृतवान् कर्म दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तम त्वमिदं वानरोत्तम दुष्करं कृतवान् कर्म दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तम त्वमिदं वानरोत्तम मानुषं धारयन् रूपम् आत्मनः शिखरे स्थितः दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तम निपत्य मम शृङ्गेषु निपत्य मम शृङ्गेषु विश्रमस्व यथा सुखम् विश्रमस्व यथा सुखम् निपत्य मम शृङ्गेषु निपत्य मम शृङ्गेषु विश्रमस्व यथा सुखम् विश्रमस्व यथा सुखम् राघवस्य कुले जातैः राघवस्य कुले जातैः उदधिः परिवर्धितः उदधिः परिवर्तितः राघवस्य कुले जातैः राघवस्य कुले जातैः उदधिः परिवर्धितः उदधिः परिवर्तितः निपत्य मम शृङ्गेषु विश्रमस्व यथा सुखम् राघवस्य कुले जातैः उदधिः परिवर्तितः सत्त्वां रामहिते युक्तम् सत्त्वान् रामहिते युक्तम् प्रत्यर्चयति सागरः प्रत्यर्चयति सागरः सत्त्वां रामहिते युक्तम् सत्त्वां रामहिते युक्तम् प्रत्यर्चयति सागरः प्रत्यर्चयति सागरः कृते च प्रतिकर्तव्यम् कृते च प्रतिकर्तव्यम् एष धर्म सनातनः एष धर्म सनातनः कृते च प्रतिकर्तव्यम् कृते च प्रतिकर्तव्यम् एष धर्म सनातनः एष धर्म सनातनः सत्त्वां रामहिते युक्तम् प्रत्यर्चयति सागरः कृते च प्रतिकर्तव्यम् एष धर्म सनातनः सोऽयं तत्प्रतिकारार्थी सोऽयं तत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति त्वत्तः सम्मानमर्हति सोऽयं तत्प्रतिकारार्थी सोऽयं तत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति त्वत्तः सम्मानमर्हति त्वन्निमित्तमनेनाहम् त्वन्निमित्तमनेनाहम् बहुमानात् प्रचोदितः बहुमानात् प्रचोदितः त्वन्निमित्तमनेनाहम् त्वन्निमित्तमनेनाहम् बहुमानात् प्रचोदितः बहुमानात् प्रचोदितः सोऽयं तत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति त्वन्निमित्तमनेनाहम् बहुमानात् प्रचोदितः योजनानां शतं चापि योजनानां शतं चापि कपिरेष खमाप्लुतः कपिलेश कमाप्लुतः योजनानां शतं चापि योजनानां शतं चापि कपिरेष खमाप्लुतः कपिलेश कमाप्लुतः तव सानुषु विश्रान्तः तवसानुषु विश्रान्तः शेषं प्रक्रमतामिति शेषं प्रक्रमतामिति तव सानुषु विश्रान्तः तवसानुषु विश्रान्तः शेषं प्रक्रमतामिति शेषं प्रक्रमतामिति योजनानां शतं चापि कपिलेश कमाप्लुतः तवसानुषु विश्रान्तः
शेषम् प्रक्रमतामिति तिष्ठ त्वं हरिशार्दूल तिष्ठ त्वम् हरिशार्दूल मयि विश्रम्य गम्यताम् मयि विश्रम्य गम्यताम् तिष्ठ त्वं हरिशार्दूल तिष्ठ त्वम् हरिशार्दूल मयि विश्रम्य गम्यताम् मयि विश्रम्य गम्यताम् तदिदं गन्धवत्स्वादु तदिदम् गन्धवत्स्वादु कन्दमूलफलं बहु कन्दमूलफलम् बहु तदिदं गन्धवत्सादु तदिदम् गन्धवत्स्वादु कन्दमूलफलं बहु कन्दमूलफलम् बहु तिष्ठ त्वम् हरिशार्दूल मयि विश्रम्य गम्यताम् तदिदम् गन्धवत्स्वादु कन्दमूलफलम् बहु तदा स्वाद्य हरिश्रेष्ठ तदा स्वाद्य हरिश्रेष्ठ विश्रम्यशो गमिष्यसि विश्रम्यशो गमिष्यसि तदा स्वाद्य हरिश्रेष्ठ तदा स्वाद्य हरिश्रेष्ठ विश्रम्यशो गमिष्यसि विश्रम्यशो गमिष्यसि अस्माकमपि सम्बन्धः अस्माकमपि सम्बन्धः कपि मुख्यत्वयास्ति वै कविमुख्यत्वयास्ति वै अस्माकमपि सम्बन्धः अस्माकमपि सम्बन्धः कपि मुख्यत्वयास्ति वै कविमुख्यत्वयास्ति वै तदा स्वाद्य हरिश्रेष्ठ विश्रम्यशो गमिष्यसि अस्माकमपि सम्बन्धः कविमुख्यत्वयास्ति वै प्रख्यातस्त्रिषु लोकेषु प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः महागुणपरिग्रहः प्रख्यातस्त्रिषु लोकेषु प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः महागुणपरिग्रहः वेगवन्तः प्लवन्तो ये वेगवन्तः प्लवन्तो ये प्लवगा मारुतात्मज प्लवगा मारुतात्मज वेगवन्तः प्लवन्तो ये वेगवन्तः प्लवन्तो ये प्लवगा मारुतात्मज प्लवगा मारुतात्मज प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः वेगवन्तः प्लवन्तो ये प्लवगा मारुतात्मजः तेषां मुख्यतमं मन्ये तेषां मुख्यतमं मन्ये त्वामहं कपिकुञ्जर त्वामहं कविकुञ्जर तेषां मुख्यतमं मन्ये तेषां मुख्यतमं मन्ये त्वामहं कपिकुञ्जर त्वामहं कविकुञ्जर अतिथिः किल पूजार्हः अदितिः किल पूजार्हः प्राकृतोऽपि विजानत प्राकृतोऽपि विजानत अतिथिः किल पूजार्हः अदितिः किल पूजार्हः प्राकृतोऽपि विजानत प्राकृतोऽपि विजानत तेषां मुख्यतमं मन्ये त्वामहं कविकुञ्जर अदितिः किल पूजार्हः प्राकृतोऽपि विजानत धर्मं जिज्ञासमानेन धर्मं जिज्ञासमानेन किं पुनर्यादृशो भवान् किं पुनर्यादृशो भवान् धर्मं जिज्ञासमानेन धर्मं जिज्ञासमानेन किं पुनर्यादृशो भवान् किं पुनर्यादृशो भवान् त्वं हि देववरिष्ठस्य त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः मारुतस्य महात्मनः त्वं हि देववरिष्ठस्य त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः मारुतस्य महात्मनः धर्मं जिज्ञासमानेन किं पुनर्यादृशो भवान् त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः
पुत्रस्तस्यैव वेगेन पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जर सदृशः कपिकुञ्जरः पुत्रस्तस्यैव वेगेन पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जर सदृशः कपिकुञ्जरः पूजिते त्वयि धर्मज्ञ पूजिते त्वयि धर्मज्ञ पूजां प्राप्नोति मारुतः पूजां प्राप्नोति मारुतः पूजिते त्वयि धर्मज्ञ पूजिते त्वयि धर्मज्ञ पूजां प्राप्नोति मारुतः पूजां प्राप्नोति मारुतः पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जरः पूजिते त्वयि धर्मज्ञ पूजां प्राप्नोति मारुतः तस्मात् त्वं पूजनीयो मे तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणम् शृणु चाप्यत्र कारणम् तस्मात् त्वं पूजनीयो मे तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणम् शृणु चाप्यत्र कारणम् पूर्वं कृतयुगे तात पूर्वं कृतयुगे तात पर्वता पक्षिणो भवन् पर्वता पक्षिणो भवन् पूर्वं कृतयुगे तात पूर्वं कृतयुगे तात पर्वता पक्षिणो भवन् पर्वता पक्षिणो भवन् तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणम् पूर्वं कृतयुगे तात पर्वता पक्षिणो भवन् तेऽभिजग्मुर्दिशः सर्वा तेऽपि जग्मुर्दिशः सर्वा गरुडानिलवेगिनः गरुडानिलवेगिनः तेऽभिजग्मुर्दिशः सर्वा तेऽपि जग्मुर्दिशः सर्वा गरुडानिलवेगिनः गरुडानिलवेगिनः ततस्तेषु प्रयातेषु ततस्तेषु प्रयातेषु देवसङ्घा सहर्षिभिः देवसङ्गासहर्षिभिः ततस्तेषु प्रयातेषु ततस्तेषु प्रयातेषु देवसङ्घा सहर्षिभिः देवसङ्गासहर्षिभिः तेऽपि जग्मुर्दिशः सर्वा गरुडानिलवेगिनः ततस्तेषु प्रयातेषु देवसङ्गासहर्षिभिः भूतानि च भयं जग्मुः भूतानि च भयं जग्मुः तेषां पतनशङ्कया तेषां पतनशङ्कया भूतानि च भयं जग्मुः भूतानि च भयं जग्मुः तेषां पतनशङ्कया तेषां पतनशङ्कया ततः क्रुद्धः सहस्राक्षः ततः क्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः पर्वतानां शतक्रतुः ततः क्रुद्धः सहस्राक्षः ततः क्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः पर्वतानां शतक्रतुः भूतानि च भयं जग्मुः तेषां पतनशङ्कया ततः क्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः पक्षां छिच्छेद वज्रेण पक्षां छिच्छेद वज्रेण तत्र तत्र सहस्रशः तत्र तत्र सहस्रशः पक्षां छिच्छेद वज्रेण पक्षां छिच्छेद वज्रेण तत्र तत्र सहस्रशः तत्र तत्र सहस्रशः समामुपगतः क्रुद्धो समामुपगतः क्रुद्धो वज्रमुद्यम्य देवराट् वज्रमुद्यम्य देवराट् समामुपगतः क्रुद्धो समामुपगतः क्रुद्धो वज्रमुद्यम्य देवराट् वज्रमुद्यम्य देवराट् पक्षां छिच्छेद वज्रेण तत्र तत्र सहस्रशः समामुपगतः क्रुद्धो वज्रमुद्यम्य देवराट्